सदा। यथा काली तथा तारा तथा छिन्ना च कुल्लुका एकमूर्तिश्चतुर्भेद देवी त्वं कालिका पुरा। एकद्वित्रिविधा देवी कोटिधानन्तरूपिणी अङ्गङ्गिङ्कुरिनामभेदै कालिकेति प्रगीयते। शम्भु पञ्चमुखेनैव गुणान् वक्तुं न ते क्षमः। चापलैर्यत्कृतं स्तोत्रं क्षमस्व वरदा भव। प्राणान् रक्ष यशो रक्ष पुत्रान् दानं धनं तथा सर्वकाले सर्वदेशे पाहि मां दक्षिणकालिके। यः संपूज्य पठित् स्तोत्रं दिवावरात्रिसन्धयो धनधान्यं तथा पुत्रं लभते नात्र संशयः। इति महाकालविरचितं श्रीमद्दक्षिणकालिका।